महालक्ष्म्यश्रकम् इन्द्र उवाच नमस्ते स्तु महामाये श्रीपीठे शुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीनमोऽस्तु ते नमस्ते गरुडारूढे कोलाशुरभयङ्करि सर्वपापहरि देवी महालक्ष्मीनमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि शर्वदुःखहरिदेवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोस्तु ते आद्यन्तरहिते देवि आदिशक्तिमहेश्वरि योगज्ञे योगशम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे महालक्ष्मी महालक्ष्मीनमोऽस्तु ते पद्माशनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मीनमोऽस्तुते श्वेताम्बर्धरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातः महालक्ष्मीनमोऽस्तुते महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठि नित्यं धनधान्यसमन्वितः त्रिकालं यः पठि नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाशुभा इति इन्द्रकृतं श्रीमहालक्ष्म्यष्टकं स्तोत्रं सम्पूर्णम्